वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवतां सर्वेषां कृते अत्र ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रियसंस्कृतसंस्थानस्य वेदव्यासपरिसरे अतिथिप्राध्यापकरूपेण व्याकरणविभागे कार्यरतः अस्मि। इदानीं शब्दरत्न व्याख्या सहिते प्रौढमनोरमा इत्याख्ये ग्रन्थे परिभाषा प्रकरणात् इको गुणवृद्धि इति सूत्रमधिकृत्य बोधयितुम् इच्छामि। अत्र पाठे इको गुणवृद्धि इति सूत्रस्य अर्थः कः इति विषयम् अधिकृत्य तथा गुणवृद्धिशब्दयोः अनुवृत्त्यावश्यकता अस्ति वा न वा इति विचारमधिकृत्य पदोपस्थितिपक्षः अत्र व्यवस्थापितः यः तं पक्षमधिकृत्य च अस्मिन् पाठे अहं पाठयितुम् ईहे। ततः प्राक् पाठनीयस्य अंशस्य परिचयं ददामि। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च सूत्रं षड्विधं स्मृतम् इत्यभ्युक्तोक्तरीत्या इदं सूत्रं परिभाषासूत्रं भवति। का नाम परिभाषा इति चेदुच्यते। परिभाषा नाम अनियमे नियमकारिणी इति। यत्र अनियमः प्रसज्यते तत्र नियमः क्रियते एतैः परिभाषासूत्रैः। गुणो भवति वृद्धिर्भवति इत्युक्ते इकः गुणो वा वृद्धिर्वा उत अनिगः गुणो वा वृद्धिर्वा इति संशये जाते इक एव गुणवृद्धि भवतः इति नियमः क्रियते अनेन सूत्रेण। वृद्धिरादैच् इति सूत्रात् वृद्धिपदम् एवं अदेङ्गुणः इति सूत्रात् गुणपदं च अनुवर्तते। अनुवृत्ते ते पदे गुणवृद्धि शब्दपरे उच्चार्य इति शब्दः अध्याह्रियते। अत्र तेन गुणवृद्धि शब्दोच्चारणपूर्वक गुणवृद्ध्योः विधानं तत्रैव इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्यर्थः सम्पद्यते। तेन त्यदादीनामः दिव औत् इत्यादौ इकः इति षष्ट्यन्तं पदं नोपतिष्ठते इति फलम्। अत्र पाठे तच्छेषपक्षं दूषयित्वा इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति पदोपस्थितिपक्षः अत्र व्यवस्थाप्यते। को नाम तच्छेषपक्षः इति अग्रे अस्मिन् पाठे स्पष्टीभविष्यति। वृद्धिरादैच् इति सूत्रात् वृद्धिपदम् एवं अदेङ्गुणः इति सूत्रात् गुणपदं च अनुवर्तते इति दीक्षितस्य आशयः। परन्तु शब्दरत्नकारस्तु गुणवृद्धिपदयोः अनुवर्तमाने सति पुनः गुणवृद्धिशब्दोपादानं गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधाने लाक्षणिकम् इत्यभिप्रयति। एतत् सर्वम् अत्र पाठे प्रतिपादितं भवति। अस्मिन् पाठे चर्चनीयाः मुख्याः अंशाः भवन्ति इको गुणवृद्धि सूत्रव्याख्या, इको गुणवृद्धि शब्द सूत्रार्थः, तत्र इकः इति षष्ट्यन्तं पदम् इति कथनं, तस्य अस्य सूत्रस्य प्रथमम् उदाहरणं, ततः परं द्वितीयम् उदाहरणं। ततः परं द्वितीयः अंशः भवति गुणवृद्धिपदानुवृत्त्यावश्यकता इति विषयमधिकृत्य। गुणवृद्धिपदानुवृत्त्या लभ्यमानः अर्थः कः इत्यंशः अत्र चर्च्यते। तदुत्तरं गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधाने इकः इति षष्ट्यन्तपदोपस्थितिरूपार्थस्य फलम्। तत्रैव सन्दर्भे गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधाने इक इति षष्ट्यन्तपदोपस्थितिरूपार्थस्य फलस्य प्रथमम् उदाहरणं। ततः पश्चात् तत्रैव द्वितीयम् उदाहरणम्। एतान् विषयान् उक्त्वा ततः परं तृतीयः अंशः अत्र चर्च्यते गुणवृद्धिशब्दानुवृत्तौ शब्दरत्नकाराशयः। तदुत्तरं चतुर्थः अंशः भवति गुणवृद्धिशब्दोच्चारणे इकः इति षष्ट्यन्तपदानुपस्थितिः। ततः परं पंचमः अंशः भवति पदोपस्थितिपक्षव्यवस्थापनम्।
अत्र त्रयः अंशाः चर्च्यन्ते। पदोपस्थितिपक्षस्य अर्थविवरणं, तदुत्तरं पदोपस्थितिपक्षे सामानाधिकरण्येन अन्वयः, पदोपस्थितिपक्षे वैयधिकरण्येन अन्वयश्च। तदुत्तरं षष्ठः अंशः भवति तच्छेषपक्षनियमपक्षयोः समत्वम्। तस्मिन्नेव भागे तच्छेषपक्षनियमयोः विवरणं दत्वा तदुत्तरं तच्छेषपक्षसमत्वात् नियमपक्षे दोषव्यवस्थापनम्। एवं ततः पश्चात् सप्तमः अंशः भवति तच्छेषपक्षे दूषणोद्धारः। तच्छेषपक्षे द्वौ दोषौ उक्तौ, तत्र प्रथमदूषणवारणोपायः आदौ, तदुत्तरं तच्छेषपक्षे द्वितीयदूषणवारणोपायश्च। एवं तच्छेषपक्षे दोषे वारिते सति तस्य उपेक्षा किमर्थं कृता इत्यमुम् अंशमाधारीकृत्य अष्टमे अंशे च प्रतिपाद्यते अत्र। इत ऊर्ध्वं पाठं प्रति गच्छामः। इको गुणवृद्धिसूत्रस्य व्याख्याम् आदौ पश्यामः। इको गुणवृद्धिसूत्रार्थः इतः प्रस्तूयते। इको गुणवृद्धि इति हि सूत्रम्। इकः गुणवृद्धि इति पदच्छेदः। इकः इति इकस् इति षष्ट्यन्तस्य अनुकरणं भवति, अर्थात् इक् शब्दात् षष्ट्येकवचन ङस् प्रत्यये कृते इकस् इति रूपम्। तस्मात् इकस् इत्यस्मात् सुप्रत्यये सुलोपे रुत्वे विसर्गे च कृते इकः इति रूपं सिद्ध्यति। एवं च इकः इत्येतस्य इकः इति षष्ट्यन्तं पदम् इत्यर्थः आयाति। वृद्धिरादैच् इति सूत्रात् वृद्धिपदम्, अदेङ्गुणः इति सूत्रात् गुणपदं च अत्र अनुवर्तते। अनुवृत्ते ते पदे गुणवृद्धिशब्दपरे उच्चार्य इति शब्दः अत्र अध्याह्रियते अस्मिन् सूत्रे। तथा च गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य यत्र गुणः वृद्धिश्च विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति सूत्रार्थः सम्पद्यते। एवं सूत्रार्थः सिद्धः। तस्य प्रथमम् उदाहरणं पश्यामः। सार्वधातुक आर्धधातुकयोः इति सूत्रमस्ति। तस्मिन् सूत्रे मिदेर्गुणः इत्यस्मात् सूत्रात् गुणः इति पदम् अनुवर्तते। सार्वधातुक आर्धधातुकयोः परयोः अङ्गस्य गुणः विधीयते अनेन सूत्रेण। सूत्रमिदम् अङ्गस्य इत्यधिकारे च पठितं वर्तते। तथा च उदाहरणं पश्यामः। भू इत्यस्मात् धातोः लट्लकारे विवक्षिते तिपि तिपं निमित्तीकृत्य कर्तरिषप् इति सूत्रेण शपि अनुबन्धलोपे च कृते भू आ ति इति जाते अङ्गस्य गुणः विधीयते अनेन सूत्रेण सार्वधातुक आर्धधातुकयोः इति सूत्रेण। सार्वधातुके प्रत्यये परे आर्धधातुके परे प्रत्यये परे च अङ्गस्य गुणः विधीयते। अत्र शप् प्रत्ययावयवः यः अकारः वर्तते सः सार्वधातुकसंज्ञकः। तिंशित् सार्वधातुकम् इति सूत्रेण तस्य सार्वधातुकसंज्ञा लभ्यते। तिङ् प्रत्ययानां षित् प्रत्ययानां च सार्वधातुकसंज्ञा विधीयते तिंशित् सार्वधातुकम् इति सूत्रेण। शप् प्रत्यये शकारस्य लशक्वतद्धिते इति सूत्रेण इत्संज्ञायाः सत्वात् अयं प्रत्ययः षित् जातः। षित्वात् अयं सार्वधातुकसंज्ञकश्च अभवत्। अतः तं षित् प्रत्ययं निमित्तीकृत्य सार्वधातुकसंज्ञा तस्य तं सार्वधातुकप्रत्ययं निमित्तीकृत्य अङ्गस्य गुणः प्रवर्तते। इदानीं मनसि संशयः जायते, स च गुणः सार्वधातुक आर्धधातुकयोः इति सूत्रेण विधीयमानः किं भकारस्य स्थाने भवति उत ऊकारस्य स्थाने भवति इति। एवं च गुणः इति उच्चार्य अस्मिन् सूत्रे गुणः विधीयते इति कारणात् इकः इति षष्ट्यन्तं पदम् उपतिष्ठते सार्वधातुक आर्धधातुकयोः इत्यस्मिन् सूत्रे। एवं च स च गुणः इकः भवति। भू इत्यङ्गे इग्वर्णः ऊकारः, तस्य स्थाने गुणे भो आति इति जाते एचोयवायावः इति सूत्रेण ओकारस्य अवादेशे भवति इति रूपं सम्पन्नम्। एवं च भू इत्यत्र भकारस्य स्थाने गुणः व्यावर्त्यते इति अस्य सूत्रस्य नियमत्वं सिद्ध्यति। इत
द्वितीयम् उदाहरणं मृजेर्वृद्धिः इति अपरं सूत्रं वृद्धिविधायकं वर्तते। वृद्धिशब्दमुच्चार्य मृजधातोः अंगसम्यकस्य वृद्धिः विधीयते अनेन सूत्रेण। अतः वृद्धिशब्दमुच्चार्य मृजधातोः वृद्धिविधानात् इकः इति षष्ट्यन्तं पदमुपतिष्ठते अस्मिन् सूत्रे। एवं सति ऋकारस्य स्थाने वृद्धौ कृतायां रपरत्वे मार्ज इति जाते जस्य शत्वे चर्त्वे मार्ट इत्येवं रूपं सिद्ध्यति। एवं च मकार जकारयोः वृद्ध्यादेशवारणं संभवति अनेन सूत्रेण इति अत्राप्यस्य नियमत्वं सुपपद्यते एव। एवं च नियमसूत्रस्य यद् लक्षणम् अनियमे नियमकारिणी इति परिभाषासूत्रस्य यद् लक्षणम् अनियमे नियमकारिणी इति तत्सामान्यं परिभाषासूत्रलक्षणम् अत्र समन्वितं दृश्यते। इतः परम् अस्मिन् सूत्रे गुणवृद्धिपदयोः अनुवृत्त्यावश्यकताम् अधिकृत्य प्रतिपादयामि। गुणवृद्धिपदानुवृत्तिः आवश्यकी, तेन लभ्यमानः अर्थः कः इति च अत्र प्रतिपाद्यते। वृद्धिरादैच् सूत्रात् वृद्धिपदम्, अदेङ्गुणः इत्यस्मात् सूत्रात् गुणपदं च अनुवर्तते। अनुवृत्ते ते गुणवृद्धिशब्दपरे उच्चार्य इति शब्दश्च अत्र अध्याह्रियते। तथा च गुणः इति शब्दमुच्चार्य इति पदमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः यत्र विधीयते वृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति अस्य सूत्रस्य अर्थः सिद्धो भवति। अयमर्थश्च पूर्वसूत्राभ्यां गुणवृद्धिपदानुवृत्त्या एव अर्थात् गुणशब्दोच्चारणपूर्वक इत्ययम् अंशः पूर्वसूत्राभ्यां गुणवृत्तिपदानुवृत्त्या एव संभवति। एतादृश अनुवृत्त्या एव लब्धेन अर्थस्य किं फलम् इति अग्रे स्पष्टीक्रियते, परन्तु अस्य अर्थस्य किञ्चित् फलम् अस्ति एव। एवं च फलवत्वात् पूर्वसूत्राभ्यां गुणवृद्धिपदयोः अनुवृत्तिः कर्तव्या एव इत्यभिप्रायः। तथा च गुणवृद्धिपदानुवर्तनेन लभ्यः अर्थः कः? गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधाने इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति। एवं च एतादृशव्याख्यायाः फलद्वयं, तत्र प्रथमं फलम् आदम् उक्त्वा द्वितीयं फलम् अग्रे प्रतिपादयामि। गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधाने इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्यस्य अर्थस्य प्रथमम् उदाहरणम् इदानीं विविच्यते। गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य च गुणः वृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति व्याख्यानस्य फलं भवति इतः ऊर्ध्वं कथ्यते। यदि अस्मिन् सूत्रे गुणवृद्धिशब्दयोः अनुवृत्तिः न स्यात् तदा गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्ययमर्थः दुर्लभः स्यात्। यद्ययमर्थः न स्यात् अस्य सूत्रस्य तर्हि अनिष्टप्रसङ्गः। कुत्र गुण इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्येतदर्थाभावे गुणशब्दोच्चारणं विना वृद्धिशब्दोच्चारणं विना यत्र गुणवृद्ध्योः विधानं तत्रापि इकः इति षष्ट्यन्तं पदम् उपतिष्ठेत। कुत्र? तथा सति त्यदादीनामः दिव औत् इत्यादिषु सूत्रेषु इकः इति षष्ट्यन्तं पदम् उपतिष्ठेत। तथा हि इदं शब्दात् प्रथमा विभक्तौ द्विवचने औ प्रत्यये विभक्तिं निमित्तीकृत्य त्यदादीनामः इति सूत्रेण मकारस्य स्थाने अकारादेशे इद अ औ इति जाते अतो गुणे इति सूत्रेण पररूपे इद औ इति जाते दकारस्य स्थाने दश्च इति सूत्रेण मकारादेशे वृद्धौ च कृतायाम् इमौ इति रूपं सिद्ध्यति। अत्र त्यदादीनामः इति सूत्रेण यद्यपि गुणसम्यकः वर्णः अकारः विहितः तथापि गुणशब्दम् अनुच्चार्य विहितः। गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते
तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्येतदर्थाभावे अत्रापि सूत्रे केवल गुणसम्यकस्य अकारस्य गुणशब्दोच्चारणं विना विधानात् अत्रापि इकः इति षष्ट्यन्तपदोपस्थितौ अकारादेशः मकारस्य स्थाने इष्टः इकारस्य स्थाने स्यात् यत्तावद् अनिष्टं। तथा सति इमौ इति रूपं न स्यात्, प्रत्युत अनिष्टमेव स्यात्। तथा त्यदादीनामः इत्यत्र इकः इति पदस्य अनुपस्थित्यर्थं गुणपदस्य अनुवृत्तिकार्या, गुणशब्दमुच्चार्य यत्र गुणः विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति वक्तव्यं। तथा सति त्यदादीनामः इत्यत्र अकारः गुणसम्यकः विहितश्चेदपि गुणशब्दमुच्चार्य न विहितः इति कारणात् तत्र इकः इति षष्ट्यन्तं पदं नैव उपतिष्ठते। तथा सति इदम् औ इत्यवस्थायां त्यदादीनामः इति सूत्रेण विधीयमानः अकारः गुणसम्यकः इकारस्य स्थाने न स्यात्, मकारस्यैव स्थाने स्यात् यस्तावद् अस्माकम् इष्टं। मकारस्य स्थाने अकारादेशे कृते तदुत्तरं पररूपे वृद्धौ दकारस्य मकारे च कृते इमौ इति इष्टरूपं सिद्ध्यति। अतः गुणपदानुवृत्त्या अयमर्थः सम्पादनीय एव। ततः परं द्वितीयम् उदाहरणं गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधाने इक इति षष्ट्यन्तपदोपस्थिते स्थितिरूपार्थस्य फलस्य द्वितीयम् उदाहरणं प्रतिपाद्यते इदानीं। दिव औत् इति सूत्रेण दिव् शब्दस्य सुप्रत्यये परे औकारादेशः विधीयते। दिव् शब्दात् सुप्रत्यये दिव्सु इति स्थिते अलोन्त्य परिभाषया दिव औत् इति सूत्रेण दिव् शब्दस्य वकारस्य स्थाने सुप्रत्यये परे औकारादेशे सु इति जाते यनादेशे च कृते द्यौसु इति जाते अनुबन्धलोपे ऋत्वविसर्गयोः कृतयोः द्यौः इति रूपं सम्पद्यते। दिव औत् इति सूत्रेण यद्यपि वृद्धिसम्यकः औकारः वर्णः विहितः तथापि वृद्धिशब्दमुच्चार्य न विहितः। गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ट्यन्तं पदमुपतिष्ठते इत्येतदर्थाभावे अत्रापि सूत्रे केवल वृद्धिसम्यकस्य औकारस्य विधानात् इकः इति षष्ट्यन्तपदोपस्थितौ औकारादेशः वकारस्य स्थाने इष्टः सः इकारस्य स्थाने स्यात्। तथा सति द्यौः इति रूपं न स्यात्, प्रत्युत अनिष्टमेव स्यात्। अतः गुणवृद्धिशब्दयोः अनुवृत्तिः अवश्यं कर्तव्या, येन गुण इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणवृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्ययमर्थः च वक्तव्यः। तेन दिव औत् त्यदादीनामः इत्यादौ गुणवृद्धिसम्यकयोः वर्णयोः विधानेपि गुणवृद्धिशब्दोच्चारणपूर्वकतया गुणवृद्ध्योः विधानाभावात् न एषु सूत्रेषु इकः इति षष्ट्यन्तं पदम् उपतिष्ठते, तथा च अनिष्टञ्च वार्यते। अतः गुणवृद्धिपदयोः अनुवृत्तिकार्या तद्वारा अयमर्थश्च सम्पादनीय एव। ततः परं गुणवृद्धिपदानुवृत्तौ शब्दरत्नकारस्य आशयं च अत्र प्रदर्शयामि। अत्र शब्दरत्नकारस्तु गुणवृद्धिशब्दयोः अनुवृत्तिं विनैव अयमर्थः लभ्यते इति अभिप्रैति। तत् कथमिति चेत् उच्यते गुणवृद्धिशब्दयोः अनुवर्तमाने सति पुनः गुणवृद्धिशब्दोपादानं सूत्रे गुणवृद्धीति शब्दस्य लाक्षणिकत्वमेव सूचयति। तच्च गुणवृद्धि इति पदं सूत्रे विद्यमानं गुणवृद्धिशब्दोच्चारणपूर्वक गुणवृद्धिविधानपरं लक्षणया वृत्त्या इत्यभिप्रैति शब्दरत्नकृत्। अतः शब्दरत्नकारदिशा गुणवृद्धिशब्दयोः अनुवृत्तिः नापेक्षिता इति इत एव स्पष्टम् अवबुध्यते। अथ चतुर्थः अंशः अत्र प्रतिपाद्यते। गुणवृद्धिशब्दोच्चारणेऽपि इकः इति षष्ट्यन्तं पदम् आद्गुणः वृद्धिरेचि इत्यत्र नोपतिष्ठते। तस्य कारणं किम् इति अत्र स्पष्टीक्रियते। यद्यपि आद्गुणः वृद्धिरेचि इत्यत्र गुणशब्दोच्चारणं कृत्वा गुणविधानेऽपि वृद्धिरेचि इत्यत्र वृद्धिशब्दोच्चारणं कृत्वा वृद्धिविधानेऽपि न तत्र इकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः। किमर्थम् इति चेत् तयोः सूत्रयोः एकः पूर्वपरयोः
इत्यस्मिन् अधिकारे वर्तमानत्वात् पूर्वपरवर्णयोः स्थाने गुणसम्यक वृद्धिसम्यकादेश विधानात् स्थानी विषयकाकांक्षायाः अर्थात् अत्र स्थानी कः इति प्रश्नस्य च अनुदयात् प्रयोजनाभावात् गुणवृद्धिशब्दोच्चारणेन गुणवृद्ध्योः विधानेऽपि न तत्र एकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः। त्यदादीनामः दिव औत् इत्यादौ तु स्थानी विषयकाकांक्षायाः जायमानत्वात् अर्थात् तत्र स्थानी कः इति प्रश्नस्य नियमेन उदयात् तत्र इकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः स्यादेव यदि गुणवृद्धि शब्दोच्चारण पूर्वक गुणवृद्धि विधानार्थकत्वं स्यात्। अतः अपि च सार्वधातुक अर्धातुकयोः मृजेर्वृद्धिः मिदेर्गुणः इत्यादौ च स्थानी विषयक आकांक्षायाः जायमानत्वात् तत्र स्थानी कः इति प्रश्नस्य नियमेन उदयात् तत्र इकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः भवत्येव। एतावता गुणवृद्धि शब्दयोः अनुवर्तने उत अननुवर्तने चर्चां कृत्वा तदूर्ध्वं वयं विचारं प्रति गच्छामः पदोपस्थितिपक्षम् अधिकृत्य। पदोपस्थितिपक्षस्य व्यवस्थापनम् इत ऊर्ध्वं पदोपस्थितिपक्षस्य व्यवस्थापनम् इति विषयम् अधिकृत्य चर्चां कुर्मः। पदोपस्थितिपक्षार्थस्य विवरणम् अत्र दीयते। इको गुणवृद्धि इति सूत्रेण इकः इति षष्ट्यन्तं पदम् उपतिष्ठते यत्र गुण इति शब्दमुच्चार्य वृद्धिरिति शब्दमुच्चार्य गुणः वृद्धिश्च विधीयते इति पदोपस्थितिपक्षः व्यवस्थाप्यते। अर्थात् इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति अयमर्थ एव पदोपस्थितिपक्षेण सूच्यते। तर्हि एतत् सूत्रार्थं श्रुत्वैव अस्माकं मनसि विचिकित्सा समुपजायते को नाम पदोपस्थितिपक्षः इति। तदुच्यते अत्र पाठे। गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते तत्र स च गुणसम्यकः वर्णः वृद्धिसम्यकः वर्णः च इकस्थाने भवति न तु अनिकः इति नियमपरकार्थकम् अनुक्त्वा गुणवृद्धि शब्दोच्चारणपूर्वक गुणवृद्धि विधायके सूत्रे इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति अस्य सूत्रस्य अर्थवर्णनमेव पदोपस्थितिपक्षः नाम। एवं रीत्या इकः इति षष्ट्यन्तं पदं यस्मिन् सूत्रे उपस्थितं भवति तस्मिन् सूत्रे संभवति सति सामानाधिकरण्येन विशेषणत्वेन अन्वयः। यदि न संभवति तदा वैयधिकरण्येन अन्वयश्च भवति। इत ऊर्ध्वम् अत्रैव सन्दर्भे पदोपस्थितिपक्षे सामानाधिकरण्येन अन्वयः नामकः पदोपस्थितिपक्षे वैयधिकरण्येन अन्वयः नामकः इति उदाहरणमुखेन प्रतिपाद्यते। इकः इति षष्ट्यन्तं पदं यस्मिन् सूत्रे उपस्थितं भवति तस्मिन् सूत्रे संभवति सति सामानाधिकरण्येन विशेषणत्वेन च अन्वेति। यथा सार्वधातुकार्धातुकयोः इत्यस्मिन् अंगाधिकारे पठिते सूत्रे इकः इति षष्ट्यन्तं पदम् उपस्थितं भवति। तत्र सूत्रे अधिकृतस्य अंगस्य इत्यस्य विशेषणं भूत्वा सामानाधिकरण्येन इगन्तस्य अंगस्य अर्थात अंगम इगंतम भवेत् एवं च इगंतम यदंगम तस्य इत्येवम् अर्थपरतया अन्वेति। तथा च सार्वधातुक आर्धधातुकयोः इत्येतस्य सूत्रस्य इगन्तस्य अंगस्य गुणस्यात् सार्वधातुक आर्धधातुकयोः परयोः इत्यर्थः संपद्यते। यदि न संभवति तत्र वैयधिकरण्येन अन्वेति। यथा मिदेर्गुणः इत्यस्मिन् सूत्रे अंगाधिकारे पठिते सूत्रे इकः इति षष्ट्यन्तं पदम् उपस्थितं भवति। तत्र मिद् धातोः हलन्तत्वात् उपस्थितस्य इकः इति षष्ट्यन्तस्य पदस्य सामानाधिकरण्येन अन्वयस्य असंभवात् मिद् धातोः अवयवस्य इकः गुणो भवति इति सा वैयधिकरण्येन अन्वयः सिद्ध्यति। अयमेव उपस्थितस्य इकः इति पदस्य सामानाधिकरण्येन अन्वयः वैयधिकरण्येन अन्वयः इति च। इत ऊर्ध्वं षष्ठमंशम् अधिकृत्य अत्र चर्चां कुर्मः। तच्छेषपक्ष नियमपक्षयोः समत्वं प्रतिपाद्य तच्छेषपक्षस्य दूषणं प्रदीयते। तद्वारा नियमपक्षेपि दोषस्य सत्वं प्रतीयते। इत ऊर्ध्वम् अयञ्च पदोपस्थितिपक्षः तच्छेषपक्षं दूषयित्वा व्यवस्थापितः। तर्हि अस्माकं मनसि
पुनः प्रश्नः कश्चन समुदेति को नाम अयं तच्छेषपक्षः इति तदत्र प्रतिपाद्यते। गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते तत्र स च गुणसम्यकः वर्णः वृद्धिसम्यकः वर्णः च इकस्थाने एव न तु अनिकः इत्यर्थवर्णनं कस्मात् कारणात् उपेक्ष्यते इति चेत् तादृशव्याख्यानस्य तच्छेषपक्षे एव परिसमाप्तिः इति। तच्छेषपक्षश्च भाष्ये दूषितः, अतः तच्छेषपक्षमधिकृत्य अत्र वक्तव्यम् आपद्यते। तद्धि तस्य शेषः तच्छेषः इति तत्पुरुषसमासो वा तत् शेषः यस्य इति बहुव्रीहि समासो वा अत्र बोध्यः। शेषः इति शब्दस्य अंगम् अथवा विशेषणम् इत्यर्थः। गुणवृद्धि शब्दोच्चारणपूर्वक गुणवृद्धि विधायके सूत्रे अंगाधिकारात् उपस्थितस्य अलोन्त्यस्य सूत्रस्य तथैव गुणवृद्धि शब्दोच्चारणपूर्वक गुणवृद्धि विधानात् उपस्थितस्य इकः इति षष्ट्यन्तस्य पदस्य च कामचारेण विशेषण विशेष्य भावेन अन्वयः भवति। अन्त्यस्य इकः इति वा इगन्तस्याङ्गस्य इति वा इगन्तस्याङ्गस्य अन्त्यस्य इति वा सार्वधातुक आर्धातुकोः इति सूत्रे अंगस्य इति सूत्रस्य अधिकारस्य सत्वात् तस्य च स्थानषष्ट्यन्तत्वात् अलोन्त्यस्य इति परिभाषा सूत्रम् उपतिष्ठते। एवं गुणः इति शब्दमुच्चार्य गुणविधानात् तत्र सूत्रे इकः इति षष्ठ्यन्तस्य पदस्य च उपस्थितौ उभयोः परस्परं कामचारेण विशेष्य विशेषण भावेन अन्वयः क्रियते। तथा च अन्त्यस्य इकः गुणो भवति अथवा इगन्तस्य अन्त्यस्य गुणो भवति इत्यर्थः लभ्यते। अयमेव तच्छेषपक्षो नाम। तच्छेषपक्षसमत्वात् नियमपक्षे दोषव्यवस्थापनम् इतः ऊर्ध्वं प्रस्तूयते। तच्छेषपक्षः दुष्टः। तच्छेषपक्षसमत्वं नियमपक्षस्यापि वर्तते, अतः नियमपक्षेपि दोषः अस्ति इत्यर्थः आयाति। तत् कथं तत् प्रतिपाद्यते इदानीं। यद्यप्ययमर्थः साधुः इति भाति तथापि मिदेर्गुणः इत्यादौ दोषः प्रसज्यते। अर्थात् तच्छेषपक्षेन यो अर्थः लब्धः सः अर्थः साधुरेव इति भाति तथापि मिदेर्गुणः इत्यादौ दोषः प्रसज्यते। कथमिति चेत् मिदेर्गुणः एवं मृजेर्वृद्धिः इत्यत्र च उपस्थितयोः अन्त्यस्य इकः इति पदयोः परस्परं विशेष्य विशेषण भावेन अन्वयः न संभवति परस्परं विरोधात्। यतः अन्ते इग्वर्णस्य अभावात् अंगस्य इगन्तत्वाभावाच्च। तथा च मिदेर्गुणः इत्यादौ स्थानिनः अनिर्णयात् गुणः वृद्धिश्च सर्वादेशत्वेन प्रवर्तेत। अतः तच्छेषपक्षः भाष्ये दूषितः। एवं तच्छेषपक्षः भाष्ये दूषितः इति कारणात् नियमपक्षेपि दोषः अस्ति इति कथं वक्तुं शक्यते इति चेत् उच्यते तस्मिन् पक्षे यादृश विशेष्य विशेषण भावः असंभवः तयोः तादृश एव विशेषण विशेष्य भाव असंभवः प्राचीनोक्त नियमपक्षेपि इति कारणात् तत्रापि नियमपक्षे पूर्वोक्त दोषस्यैव समुद्भवात् नियमपक्षोऽयं तच्छेषपक्षसमत्वात् त्याज्यः भवति। अतः तच्छेषपक्षत्वात् नियमपक्षः त्यज्यते। एतावता तच्छेषपक्ष नियमपक्षयोः समत्वं प्रतिपाद्य उभयत्रापि दोषव्यवस्थापनं कृतम्। इतः परं शब्दकौस्तुभे भट्टोजिदीक्षितेन तच्छेषपक्षस्य दूषणं वारितं वर्तते। तत्र द्वाभ्याम् उपायाभ्यां तच्छेषपक्षे दूषणवारणं कृतं वर्तते। तत्र क्रमशः एकैकम् उपायं पश्यामः। तच्छेषपक्षे दूषणोद्धारः शब्दकौस्तुभे प्रोक्तः भट्टोजिदीक्षितेन। स च दूषणोपायश्च इत्थम्। मिदेर्गुणः इति सूत्रस्थस्य मिदेः शब्दस्य तादृशं व्याख्यानमुच्यते येन अयं दोषः परिहृतो भवति। तच्छेषपक्षाश्रयणे मिदेर्गुणः मृजेर्वृद्धिः इत्यत्र दोषः। मिदेर्गुणः इति सूत्रस्थस्य मिदेः इति शब्दस्य तादृशं व्याख्यानं क्रियते येन अयं दोषः परिहृतो भवति। मिदेः इत्यस्य मिदः इहि मिदिः अर्थात् मिद्धात्वयवः इकारः इत्यर्थः संपन्नः। मिदः इहि मिदिः तस्य मिदेः अर्थात् मिद्धात्वयवस्य इकारस्य इत्यर्थो निष्पद्यते। तथा च
मिदेर्गुणः इत्यत्र मिद् धातोः इकारस्यैव गुणविधानात् अत्र स्थानिनः सुस्पष्टतया निर्णयात् न अलोन्त्यस्य इति परिभाषा सूत्रम् उपतिष्ठते। एवं गुण इति शब्दमुच्चार्य गुणविधानेपि न तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते। तथा च मिदेर्गुणः इत्यत्र उभयोरपि अनुपस्थित्या न परस्परं विशेषण विशेष्य भावेन अन्वयस्य आवश्यकता। अतः मिदेर्गुणः इत्यत्र दोषस्यैव अभावात् न तच्छेष पक्षाश्रयने तस्मिन् सूत्रे दोषः। तच्छेष पक्षे द्वितीय दूषण वारणोपाय कथम् इति पश्यामः। तच्छेष पक्षाश्रयने मृजेर्वृद्धिः इत्यत्र द्वितीयः दोषः उद्भावितः आसीत्। सोऽपि दोषः अत्र परिह्रियते। मृजेर्वृद्धिः इति सूत्रोत्तरम् अचोन्यनिति इति सूत्रं वर्तते। च मृजेर्वृद्धिः इत्यत्र मृजेर्वृद्धिरचः इति एकं सूत्रं, ङिति इति एकं सूत्रमिति योगद्वयकरणेन अथवा उत्तरस्मिन् सूत्रे विद्यमानं यद् अचः इति पदं तद् मृजेर्वृद्धिः इत्यत्र योजनेन मृजेर्वृद्धिरचः इत्येकं सूत्रं, ङिनिति इति अपरं सूत्रमिति योगद्वयकरणेन मृजेर्वृद्धिः अचस्थाने भवति इत्यर्थसिद्ध्या अत्रापि सूत्रे स्थानिनः सुस्पष्टतया निर्णयात् न अलोन्त्यस्य इति परिभाषा सूत्रस्य उपस्थितिः नापि वृद्धिशब्दमुच्चार्य वृद्धिविधानेन तत्र इकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः इति उभयोः न वा परस्परं विशेषण विशेष्य भावेन अन्वयस्य संभवः इति मृजेर्वृद्धिः इत्यत्रापि दोषः परिहृतो वर्तते। अतः इको गुणवृद्धिः इत्यस्मिन् सूत्रे तच्छेष पक्षाश्रयेण न कश्चन दोषः अस्ति इति अत्र दीक्षितेन शब्दकौस्तुभे प्रतिपादितः वर्तते। तथापि अस्मिन् तच्छेष पक्षे दोषणोद्धारे कृतेपि तस्य उपेक्षा कृता दृश्यते। किमर्थं? तस्य कारणं किम्? एवं सति पक्षोऽयं किमर्थं दूषितः यद्यस्य दोषासत्वे अपि च पदोपस्थिति पक्ष एव किमर्थं व्यवस्थापितः भाष्यकारेण इति चेद उच्यते। किङिति च इति सूत्रं किङिन्निमित्ते इग्लक्षणे गुणवृद्धि न स्तः इति तस्य सूत्रस्य अर्थः। इग्लक्षणे गुणवृद्धि न स्तः इत्यस्य इकः इति शब्दमुच्चार्य ये गुणवृद्धि न प्राप्नुतः ते न स्तः इत्यर्थः। एवं सति नियमपक्षाश्रयने अथवा तच्छेष पक्षाश्रयने वा इकः इति पदं नोपस्थितं भवति। तथा च भिन्नम् इत्यादौ लघूपधगुणे प्राप्ते किङिति च इति सूत्रेण गुणवृद्धि निषेधो न स्यात्। यतः इकः इति षष्ट्यन्तस्य पदस्य तत्र अनुपस्थित्या निषेधा प्रवृत्तिः कारणम्। तेन गुणे कृते अनिष्टं स्यात्, भिन्नमिति रूपं न स्यात्। अतः भिन्नमित्यादौ किङिति च इत्यत्र गुणनिषेधो यथा स्यात् तदर्थं पदोपस्थिति पक्षः आश्रयनीय एव। तथा च मिदेर्गुणः इत्यादौ तच्छेष पक्षाश्रयने दोषाभावेपि भिन्नमित्यादौ लघुपदगुणे कर्तव्ये दोषस्य सत्वात्। नेक्स्ट, तच्छेष पक्षः त्याज्य एव तत्समकक्षत्वात् प्राचीनोक्त नियमपक्षोऽपि परित्यज्यते एव राद्धान्तः। तथा च इकः इति षष्ट्यन्तं पदमुपतिष्ठते इति भाष्यकारोक्त पक्ष एव सर्वात्मना स्वीकर्तव्यः, तत् स एव ज्यायान् पक्षः। अतः पदोपस्थिति पक्ष एव समीचीनः इति सिद्धान्तीक्रियते अत्र इति शम्।